सप्तचत्वारिंशः सर्गः। कपिसेना प्रत्यागमनम्। दर्शनार्थं तु वैदेह्याः सर्वतः कपियूथपाः व्यादिष्टाः कपिराजेन यथोक्तं जग्मुरञ्जसा। सरांसि सरितः कक्षानाकाशं नगराणि च नदीदुर्गां स्थिता शैलान् विचिन्वन्ति समन्ततः। सुग्रीवेण समादिष्टाः सर्वे वानरयूथपाः तत्र देशान् विचिन्वन्ति सशैलवनकाननान्। विचित्य दिवसं सर्वे सीताधिगमने धृताः समायान्ति स्म मेदिन्यां निशाकालेषु वानराः। सर्वर्तोकांश्च देशेषु वानराः सफलान्द्रुमान् आसाद्य रजनीं शय्यां चक्रुः सर्वेष्वहस्तुते। ततः प्रथमं कृत्वा मासे प्रस्रवणं गताः कपिराजेन संगम्य निराशाः कपियूथपाः। विचित्य तु दिशं पूर्वां यथोक्तां शुचिभिः सह अदृष्ट्वा विनतः सीतामाजगाम महाबलः। उत्तराञ्च दिशं सर्वा विचित्य स महाकपिः आगतः सह सैन्येन वीरः शतबलिस्तदा। सुषेणः पश्चिमामाशां विचित्य सह वानरैः समेत्य मासे सम्पूर्णे सुग्रीवमुपचक्रमे। तं प्रस्रवणमपकृष्टं समासाद्याभिवाद्य च असीनं सह रामेण सुग्रीवमिदमब्रुवन्। विचिताः पर्वताः सर्वे वनानि नगराणि च निमग्नाः सागरान्ताश्च सर्वे जनपदाश्च ये गुहाश्च विचिताः सर्वास्त्वया याः परिकीर्तिताः। विचिताश्च महागुल्मा लता विततिसन्तताः गहनेषु च देशेषु दुर्गेषु विषमेषु च सत्त्वान्यतिप्रमाणानि विचितानि हतानि च। उदाराः सत्त्वाभिजनो महात्मा च मैथिलीं द्रक्ष्यति वानरेन्द्र। दिशन्तु यामेव गता तु सीता तामास्थितो वायुसुतो हनूमान्। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां किष्किन्धाकाण्डे कपिसेना प्रत्यागमनन्नाम सप्तचत्वारिंशः सर्गः। जानकीकान्तस्मरणं जय जय राम राम।